ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतं प्रथमस्कन्धः अधः सप्तदशोऽध्यायः। सूत उवाच तत्र गोमिथुनं राजा हन्यमानम् अनाथवत् दण्डहस्तं च वृषलं ददृशे नृपलाञ्जनं वृषं मृळानधवलं मेहन्दम् इव बिभृतम् वेपमानं पदैकेन सीदन्तं शूद्रताडितं गां च धर्मदुःखां दीनां भृशं शूद्रप्रदाहतां विवत्सां साधुवदनां क्षामां यवसमिच्छतीं पप्रच्छद्रथमारूढः कार्तस्वरपरिच्छदं मेघगम्भीरया वाचा समारोपितकार्मुकः कस्त्वं मच्छरणे लोके बलाधंस्य बलान् बली नरदेवोऽसि वेषेण नडवत्कर्मणा द्विजः यस्त्वं कृष्णे गदे दूरं सह गान्धीवदस्न्वना शोच्योऽस्य शोच्यान् रहसि प्रकरन् वदमर्हसि त्वं वा मृळानधवलः पादैर्न्यूनपदाचरन् वृषरूपेण किं कश्चित् देवो न परिखेदयन् न जादु पौरवेन्द्राणां दोर्दण्डपरिरम्भिते भूतले नुपतन्त्यस्मिन् विना ते प्राणिनां शुचः मा सौरभेयानुशुचो व्येतु ते वृषलाद्भयं मारोदिदम्बभद्रं ते खलानामयिशास्तरी यस्य राष्ट्रे प्रजा सर्वा स्त्रस्यन्ते साध्वस्यादुभिः तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भगो गतिः एष राज्ञां परो धर्मो ह्यातानामार्तिनिग्रहः अत एनं वधिष्यामि भूदद्रुहमसत्तमम् को वृश्चत्तव पादां स्त्रीन् सौरभेय च दुष्पथं मा भुंस्त्वादृशा राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् आख्याहि वृषभद्रं वसाधूनाम कृतासगसाम् आत्मवैरूप्यकर्तारं पार्थानां कीर्तिदूषणं जनेनागस्य खं युञ्जन् सर्वतोऽस्यच्च मद्भयं साधूनां भद्रमेव स्यात् साधु धनमने कृते अनागस्विक भूतेषु य आकस्कृन्निरङ्कुशः आर्तहास्मि भुजं साक्षात् मार्त्यस्यापि सद्गदं राज्ञो हि परमो धर्मः स्वधर्मस्थानुपालनं शासदोऽन्यान् यथा शास्त्रम् अनापद्युत्पदानिह धर्म उवाच एतद्वपाण्डवेयानां युक्तमार्ता भयं वचः येषां गुणगणैः कृष्णो दौत्यादौ भगवान् कृतः न वयं क्लेशबीजानि यतस्युः पुरुषर्षभः पुरुषं तं विजानीमो वाक्यभेदविमोहिताः केचिद्वकल्पवसना आहुरात्मानमात्मनः दैवमन्ये परे कर्म स्वभावमपरे प्रभुम् अप्रतर्क्यादनिर्देश्याद् दिदिक्षेष्वभिनिश्चयः अत्रानुरूपं राजर्षे विमर्श्य स्वयमीनशया सूत उवाच एवं धर्मे प्रवदति स सम्राड्द्विजः सत्तमं समाहितेन मनसा विखेदपर्यच्चष्टतं राजोवाच धर्मं ब्रवीषि धर्मज्ञ धर्मोऽसि वृषरूपदृक् यदधर्मकृतस्थानं सूचकस्यापि तद्भवेत् अथवा देवमायाया नूनं गतिरगोचरा चेतसा वजश्चापि भूतानामिति निश्चयः तपः शौचं दया सत्यम् इति पादा कृते कृताः अधर्मां शैस्त्रयो भग्ना स्मयं सङ्गमदैस्तव इदानीं धर्मपादस्ते सत्यं निर्वर्तयेद्यतः तं जिक्रक्ष्यत्य धर्मो अयनं मृदते दिदकलिः इयं च भूर्भगवता न्यासितोरुबरा सती श्रीमद्भिस्तत्पदन्यासैर् कृतकौतुका शोचत्यश्रुकला साध्वी भूर्भगे वोत्सिदादनाः अब्रह्मण्या नृपव्याजाः शूद्रा मोक्ष्यन्ति मामिति
इति धर्मं महीं चैव सान्त्वयित्वा महारथः निशातमाददे खड्गं कलये धर्मकेतवे तं जिघांसुमभिप्रेत्य विहाय नृपलाञ्जनं तत्पादमूलं शिरसा समगाद्भयविह्वलः पतितं पादयोर्वीरः कृपया दीनवत्सलः शरण्यो नावदिश्लोक्य आह चेदं हसन्निव राजोवाच न ते गूढाकेश यशोददारां बन्धाजलेर्लैव भयम् अस्ति किञ्चित् न वर्तितव्यं भवदा कदञ्जन क्षेत्रे मदीये त्वधर्मबन्धुः त्वां वर्तमानं नरदेवदेहे श्वनुप्रवृत्तो यमधर्मपृगः लोभानृतं चौर्यमनार्यमङ्हो ज्येष्ठा च माया कलहश्च बदम्बः न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मावर्ते यत्र यजन्ति यज्ञैः यज्ञेश्वरं यज्ञविधानविज्ञाः यस्मिन् हदिर्भगवान् निजम्यमानः इज्यामूर्तिर्यजदां शन्दनोति कामानमोकान् स्थिरजग्मनाः अन्तर्बहिर्वायुरिवैष आत्मा सूत उवाच परीक्षितैव मदादितः स कलिर्जादवे पदुः तं युध्यतासि माहेदं दण्डपाणिमिवोद्यतम् कलिरुवाच यत्र क्वचन वत्स्यामि सार्वभौमौ तवाज्ञया लक्ष्ये तत्र तत्रापि त्वामातेषु शरासनं तन्मे धर्मबुर्दां श्रेष्ठ स्थानं निर्देष्टुमर्हसि यत्रैव नियतो वत्स्य आदिष्टांस्तेऽनुशासनम् सूत उवाच अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ द्यूतं पानं स्त्रियः सूना यत्राधर्मश्च दुर्विधः पुनश्च याजमानाय जातरूपम् अदात् प्रभुः ततो नृतं मदं कामं रजो वैरं च पञ्चमम् अमूनि पञ्चस्थानानि ह्यधर्मप्रभवः कलिः औत्तरेयेण दत्तानि न्यवसत्तनिशेषकृत् अधैतानि स सेवेते बुभूष पुरुष क्वचित् विशेषदो धर्मशीलो राजा लोकपतिर्गुरुः वृषस्य नष्टां स्त्रीन् पादान् तव शौचं दयामिति प्रतिसन्दद आश्वास्य महीं च समवर्धयद् स एष एतर्ह्यद् धासत्य आसनं पार्थिवोचितं पितामहेनोपन्यस्तं राज्ञारण्यं विवीक्षता आस्ते धुना स राजर्षिः कौरवेन्द्रश्रीलोलसन् गजाह्वये महाभागश्चक्रवर्ती बृहश्रवाकाम् इत्थं भूदानभावो मम अभिमन्युसुतो नृपः यस्य पालय दक्षोणीं यूयं सत्राय दीक्षिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कलिनिग्रहे नाम सप्तदशोऽध्यायः सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।